गुरुद्वहो गुणनिधिः गुरुश्रेष्ठो गुरुप्रियः सुरत्कुमारयोगीन्द्रः रामनामसुजीवनः ज्ञानवान् धर्मवान् धर्म रक्षणैकधुरन्धरः ध्यानवान् सत्यवान् धर्मी भक्तरक्षणपण्डितः कर्मयोगी ज्ञानयोगी भक्तपालनतत्परः जितकामः जितक्रोधः जितासूयो जितेन्द्रियः तापत्रयविनिर्मुक्तः रामनामजपप्रियः अरविन्दमुनिप्राप्त ज्ञानचक्षुरतीन्द्रियः रमणर्षि गुरुप्राप्त दिव्यज्ञानप्रभाववान् रामदास गुरुप्राप्त राममन्त्रैकजीवनः कञ्चुकोष्णीशवान् स्वामी कृपापूर्णविलोचनः करोपात्तनारिकेळ करण्डवरभूषणः पञ्चकच्छवस्त्रधारी योगवस्त्रविभूषितः पञ्चपातकपापघ्नः पन्नगासनभक्तिमान् पुन्नागतरुमूलस्थः रघुनाथसुसेवकः नामसङ्कीर्तनोत्साही कीर्तनोचितनर्तनः शिवात्मा शिवसङ्कल्पः शिवधर्मपरशिवः शिवकृत्यः शिवेष्टश्च शिवकर्मा शिवप्रियः शिवभक्तः शिवाकारः शिवकार्यधुरन्धरः शिवाचार शिवाख्यश्च शिवभक्तवरशुभः शिवशीलः शिवगुणः शिवचित्तः शिवादरः शिवारुणेशतनयः शिवभक्तिमतांवरः शिवस्वभावः शिवदः शिवकायः शिवोत्सुकः शिवसङ्कीर्तनोत्साही शिवरामजपप्रियः शिवाभिधः शिवमतिः शिवरामसमाश्रयः शिवक्षेत्रनिवासी च शिवभक्तप्रपूजकः सर्वसज्जनसम्पूज्यः सारज्ञसंशयापहः तेजोवान् नीतिमान्येता मेधावी विनयान्वितः तपोवान् कीर्तिमान् धन्य क्षमा शान्तिदयान्वितः समाधिस्थो मुनिश्रेष्ठः सुखदुःखसमोऽयमी आत्मवान् सत्यसङ्कल्पः दुष्टदूरो दयापरः अजातशत्रुरानन्दे भक्तक्षेमपरायणः हतपापो हिताकाङ्क्षी तमोदूरो महामनाः स्थिरप्रज्ञो जितामर्षः जितसंसारबन्धनः कालज्ञो नित्यतृप्तश्च कलिकल्मषनाशनः निर्ममो निरहङ्कार निजभक्तसुरक्षणः
गुणवान् भवतापघ्न नियन्ता ज्ञानसागरः मितभाषी महादीप्तः ध्यानस्थः मुक्तिमार्गगः तपोधनो जनश्रेष्ठः तत्त्वज्ञानविचक्षणः ज्ञानदान गानदक्षः योगयज्ञविवेकवान् विष्णुप्रियो विष्णुदासः विष्णुसेवापरायणः वैष्णवो विष्णुसंरक्तः विष्णुनामैकजीवनः विष्णुचित्तः विष्णुभक्तः विष्णुमायाविवर्जितः विष्णुगानप्रियो विष्णु भक्तिगानविचक्षणः विश्वम्भरो विश्वमान्यः विश्वसेवापरायणः विमलो विजयो विष्णु भक्तिमार्गप्रचारकः विजिताखिलसंसारः विनतैकदयापरः वाग्मी वामनभक्तश्च वरदो वरदायकः विश्वोपकारनिरतः विजितेन्द्रियमानसः विपापो विषयक्रोधी विष्णुकृत्यसमाश्रयः विश्वारामो विमुक्तश्च वैराग्यगुणभूषितः विकल्पदूरो विश्वात्मा विष्णुभक्तप्रियङ्करः विश्वक्रोधी वीतभयः वेदविज्जनमानितः वेदान्तविद्विभुर्वेत्ता विश्वचक्षुर्विधिप्रियः विश्रुतो भुवनश्रेष्ठः वैकुण्ठपतिसेवकः विषमाक्षप्रियो विद्वान् विशुद्धगुणसंयुतः श्रीकरः श्रीपतिध्यानी श्रीरामध्यानतत्परः श्रीनिवासप्रियः शान्तः शाक्तशक्तिमतांवरः श्रीनिधिः श्रीमतां श्रेष्ठ सीतारामपरायणः श्रीचित्त श्रीपरश्रीमान् श्री सीतापतिभावुकः मनस्वी मानवान् मान्यः मनस्वी मङ्गलप्रियः मानी मानवतां श्रेष्ठः महनीयगुणाश्रयः मधुरो मधुरालापः मधुरेक्षणसुन्दरः मृदुभाषी मर्त्यसिंहः मनुपो मानवेष्टदः मङ्गलो मङ्गलाकारः सर्वमङ्गलवर्धनः मोहापहो मानवेष्टः मुक्तिमार्गप्रदर्शकः महितो मानवै पूज्यः महतामग्रणीर्महान् मणिमन्त्रविशेषज्ञः मङ्गलस्मितसुन्दरः मर्त्यपापक्षयकरः मानुषव्याधिनाशनः मन्दस्मेरलसद्वक्त्रः मोहलोभनिवारकः महापातकसंहारी शोकनाशनतत्परः रामनाथ महामन्त्र रहस्यज्ञो रघुप्रियः
निश्चिन्तो निरहङ्कारः निरीहो भयनाशनः रामः रमानिष्ठः रामदासगुरुप्रियः सदा रामजपप्रीतः सज्जनाराधनप्रियः रमणस्मरणासक्तः करुणामयविग्रहः अरुणाद्रीशसन्तुष्टः शरणागतरक्षकः अखण्डरामनामेष्टः खण्डिताशेषदुष्कृतिः जय राममन्त्रजप्ता सीताराममनुप्रियः पुण्यतारकमन्त्रज्ञः संसारार्णवतारणः श्रीरामः सुरथो योगी कुमारो मर्त्यपालकः रामप्रियो रामरूपः रमा रामगुणाश्रयः सदानन्दि सदा तुष्टः सीतारमणचिन्तकः आशुतोषी क्षमाशीलः महामेधाः महातपाः वरिष्ठो ब्रह्मवर्चस्कः गरिष्ठो श्रेयसां निधिः गुहमित्रो गुहप्रीतः लक्ष्मणाग्रजपूजकः नियतः करुणामूर्तिः यतभावो यतेन्द्रियः अव्यग्रो विनयाकारः तालवृन्तधरो वरः पुण्यात्मा पुण्यचारित्रः पुण्यश्रवणकीर्तनः सिद्धिमान् सिद्धिदाता च सिद्धिदः सिद्धवैभवः सर्वलक्षणसम्पन्नः सर्वकल्याणशेवधिः सर्वपूज्यः सर्ववन्द्यः रामसेवापरायणः रामगानप्रवीणश्च नामयज्ञपरायणः रामनामप्रभावज्ञः रामलक्ष्मणसेवकः स्मितसुन्दरवक्त्राब्जः दीनार्तपरिरक्षकः कुशलः कुशलाकाङ्क्षी साधुपालनलोलुपः कल्याणधर्मसारज्ञः पुण्यकर्मविशारदः निश्चलो निस्तुलो नित्यः नित्यमार्गसमाश्रयः नित्यरामजपे तुष्टः नित्यमङ्गलकीर्तिमान् नित्यपारायणप्रीतः नित्यरामगुणोज्ज्वलः कल्याणदृष्टिः कल्याणकाङ्क्षी कल्याणकार्यवित् कल्याणरामतत्त्वज्ञः कल्याणगुणभूषणः कृतज्ञः कृतकर्तव्यः कालदेशविदाम्बरः कल्याणवचनोदारः कल्याणवरदायकः कल्याणकृत्कर्मवीरः कामक्रोधविवर्जितः कल्याणरामध्यानैकमानसकलिनाशनः कल्याणगुणसम्पूर्णः कल्मषघ्नः कृतादरः कुत्सितारिः कुमाराख्यः कामघ्नः कामितार्थदः
भक्तानां कल्पवृक्षश्च कलिपापविनाशनः कल्याणरूपः कल्याण धर्मानुष्ठानतत्परः कल्याणसीता सत्पुत्रः कमलापतिभावुकः कल्याणवीक्षणः पूत कल्याणकरुणालयः दिव्यदृष्टिः दिव्यमूर्तिः सुमुखः शुभदर्शनः अकळङ्कमनोबुद्धिः कपटत्वविवर्जितः देवभक्तः देशभक्तः साधुभक्तः सदुत्तमः शिष्यसन्तोषसंदायी श्रुतमङ्गलदायकः निःसीमवैभवः सीता राममन्त्रविशारदः विश्वख्यातो विश्वगुरुः विश्वभूतहिते रतः नित्यतोषी नित्यपूज्यः नित्यनामपरायणः नित्यदाता नित्यपुष्टः नित्यब्रह्मविदुत्तमः सत्योपदेष्टा सत्यस्थः सत्यधर्मप्रदर्शकः सत्यात्मा सत्यसङ्कल्पः सत्यब्रह्मप्रतिष्ठितः कृतार्थः कृतकार्यश्च करुणाशीलसागरः निस्तर्कः संशयच्छेता निष्काम्यकरुणोद्यतः परिपक्वमतिः पूज्यः सुकृती सुकृतप्रदः त्यागी योगी मनीषी च परिपूर्णमनोरथः आम्नाय विज्जनैर्वन्द्यः पुण्डरीकसमाननः अरुणाचलवास्तव्यः करुणानिलयोद्भुतः अपीतकुचदेव्यास्तु प्रियपुत्रः सुदर्शनः सरसालापचतुरः सामरस्य विधायकः रामराज्यप्रतिष्ठाता रामनामैकनिष्ठितः तपस्वी तपनाभश्च तापशोकनिवारणः अप्रमेयगुणग्रामः सुप्रभः शुभवीक्षणः साधुमार्गस्थितो वर्यः साधुसङ्घपरिवृतः सुमेधाः वेदसारज्ञः सर्वात्मगुणसंश्रयः पावनो मनुजश्रेष्ठः भवबन्धविकर्तनः अनन्तगुणसम्पूर्णः दीनबन्धुरिनद्युतिः विक्रमी विषयक्रोधी राघवध्यानतत्परः अनुकूलमनाः शान्तः साधुरक्षणपण्डितः मधुराननश्च मधुरः करुणामधुराननः राममन्त्रार्थतत्त्वज्ञः रामदासगुरोर्मतः सामदानक्रियाकाङ्क्षी साधुलोकप्रियङ्करः जनाराध्यः जनैर्वन्द्यः जनसेवाधुरन्धरः रामतारकवेदान्त सारज्ञः रामबान्धवः समाधानप्रियः पूर्वपुण्यसेवाविचक्षणः सीताबन्धुः रामसीता
लक्ष्मणप्रीतिकृत् शिवः नीतिकृत् प्रीतिकृत् भीतिनाशनो भवनाशनः समस्तभक्तसुलभः सर्वापद्विनिवारकः परिशुद्धाशयः स्निग्धः देवकार्यपरायणः गुणोन्नतः पूर्णपुण्यः बुधगण्यबुधप्रियः परवित् पारदृष्ट्वा च परतत्त्वप्रतिष्ठितः दोषज्ञो दोषद्रष्टा च सर्वदोषविनाशनः तरुणार्कसमच्छायः करुणामयलोचनः वासनादोषरहितः नानाभाषाविशारदः पवित्रः पतितोद्धर्ता पवित्रगुणसंयुतः पवमानः भवत्राता भवबन्धुः भवप्रियः अत्यन्तसुलभः सौम्यः दुष्टकामविनाशनः कामक्रोधादिसंहर्ता धृतिमान् ध्यानसंस्थितः निर्व्यथः निरवध्यश्च दिव्यचैतन्यसंयुतः सर्वक्षेमकरः शुद्धः रामयोगविशारदः शुद्धात्मा निर्विकारश्च निराशो नियतक्रियः सिद्धिमान् सिद्धसङ्कल्पः स्थैर्यवान् स्थिरमानसः वेदवान् मोदवान् मौनी मितभाषी महामुनिः अहंभावविहीनात्मा शरणागतवत्सलः समदृष्टिः समाधानी सर्वतत्त्वविचक्षणः प्रत्यग्रप्रतिभः प्राज्ञः पूरिताशेषवाञ्छितः सूर्यतेजाः सूर्यमन्त्री सूरिः रामैकमानसः सन्मनाः सत्यवाक्यश्च सत्यवृत्तान्तकोविदः सुखदः ब्रह्मविश्वासी शुभकृत्यः कृपाविलः प्रसन्नवदनो वीरः रामगीतविशारदः विद्यावान् दीनसङ्कष्टनाशनो दीर्घदर्शनः दीर्घदर्शी प्रौढचित्तः लोकसेवापरायणः कञ्चुकीकरुणारूपः सर्वपूज्यगुणोज्ज्वलः सर्वमान्यः सर्ववन्द्यः सर्वपूज्यः सनातनः सर्वजुष्टः सदा तुष्टः शान्तसौम्येक्षणः शुचिः सत्कर्मा सज्जनोत्कृष्टः निर्ममो भूतवत्सलः सुमानसः सुवर्चस्कः सुतेजाः भास्करद्युतिः निरस्तपापसङ्घातः प्रशस्तश्रीशपूजकः निन्दाहीनो द्वेषहीनः निरुपाधिगुणाश्रयः निराकाङ्क्षी नित्ययुक्तः निर्वेगः निरतिक्रमः निरशः रामनामाशः लोककामविवर्जितः श्लोकवान् सुकृताकारः मुक्तसंसारबन्धनः मुक्तिमार्गप्रयाणी च
शिष्टवर्गप्रपूजितः सर्वसङ्कष्टहरणो दुष्टघ्नश्च सदग्रणीः भक्तिवश्यो भक्तवश्यः सदा सरसभाषणः श्रीरामचरितोत्साही श्रीरामनाममानसः रामनामोपदेशेन भक्तमङ्गलवर्धनः श्रीरामभजनासक्तः रामनामपराननः रामनामविशेषज्ञः रामसेवैकमानसः निर्मत्सरो ह्यदुःखश्च राघव प्रेमवर्धनः रामदूतप्रीतचित्तः रामसिद्धान्तकोविदः उपकारगुणोपेतः शत्रुघ्नभरतप्रियः गुहसुग्रीवयोरिष्टः विभीषणगुणप्रियः पूर्वपुण्याकृतिः पूत पुण्यरामकथाप्रियः निरवद्यगुणश्रेष्ठो निर्णयातीतवैभवः आश्रमीश्रमहन्ता च सकलाह्लादवीक्षणः आश्चर्यावह वृत्तान्तः सत्पालः सत्परायणः महिताशयसम्पन्नः सर्वाशापरिवर्जितः प्रसन्नचित्तः प्रौढात्मा प्रसन्नमुखपङ्कजः युक्तिमान् बुद्धिमान् शीली सूक्तिमान् युक्तमानसः मुक्तिमान् रिपुवर्गघ्नश्च सत्यवान् सात्विकः सुधीः सर्वमुक्तो विशुद्धात्मा स्थिरधीः स्थिरमानसः सर्वभक्तपरित्राता रघुनायकसेवकः सुजनाभिनुतः सूरिः सनकादिसमद्युतिः पुन्नागवृक्षतत्त्वज्ञः पुरुषोत्तमभावुकः मर्त्याभीष्टप्रदो मान्यः ममतादोषनाशनः वर्णनीयगुणोपेतः वर्ण्यः पूर्णकलान्वितः पुष्कलाशयसम्पन्नः पुष्टस्तारकनामभिः रामनामव्रतीधीरः रामनाममुखोज्ज्वलः दुष्कार्यकरणद्वेषी सत्कार्यकरणोद्यतः बुधाग्रणीः बुधश्रेष्ठः बुधपालनतत्परः सुप्रबोधः प्रीतचेताः राघवप्रियकार्यकृत् ज्ञानविज्ञानवान् दिव्यज्ञानसम्पन्नमानसः हितकारी हितप्रीतः हितसंरक्षणोद्यतः श्रेयस्करो भूतिकरः वर्चस्वी मानवाश्रयः ज्ञानक्रतुकरः पुण्य यज्ञकार्यप्रमोदवान् वीतशोको वीतभीतिः वीतदोषो दिवाकरः विनीतहृदयो वीतमोहः शोकनिकृन्तनः अमेयात्मा रमा राम मारुतिप्रियकारकः
वर्णनीयस्वभावाढ्यः पुण्यदिव्यगुणाकरः नीतिज्ञो नयशास्त्रज्ञः परचित्तप्रमोदनः रामाह्लादकरो राम पूतनामसमाहितः अन्नदानप्रियः प्रीतः पक्षपातविवर्जितः भाषाविशारदो नाना विद्याविषयपण्डितः अव्ययः भक्तरोगघ्नः भिषग्वर्यः कृपाद्भुतः आर्तत्राणपरो धन्यः नामकीर्तनकोविदः पुराणज्ञः कृपापूर्णः परतत्त्वविचक्षणः बन्धमोक्षकरो बन्धुः मोक्षविद्या प्रदर्शकः तीर्णसंसारजलधिः विनष्टविषयेन्द्रियः अत्वरः सरसालाप चतुरः विधृतव्रतः शेषशायी दयापात्रः कपर्दिमननप्रियः ईषणत्रयनिर्मुक्तः रामनामविभूषणः आपन्नजनसन्त्राता प्रसन्नहृदयान्वितः कमनीयवचाः कान्तः कमनीयव्रताश्रमी कमनीयः कलावेत्ता कमनीयगुणाश्रयः कमनीयशीलसंयुक्तः कमनीयस्वभाववान् कर्ता धर्ता नियन्ता च भर्ता परमपावनः श्रोता च गायको वक्ता त्राता मन्ता जनोत्तमः भूतिमान् द्युतिमान् देवः कान्तिमान् हितकार्यवान् समये समयद्वेषी समयाचारवर्जितः कल्याणकर्मनिरतः कलिताखिलपूरणः नन्दनीयगुणो अनन्तः वन्दनीयपदोज्ज्वलः आनन्दहृदयो ह्रष्टः मायामोहविवर्जितः अभिरामगुणोदारः रघुरामपरायणः ख्यातस्तुत्यो अनवद्यश्च सवित्रिप्रतिमद्युतिः अनपेतार्यकारुण्यः जनानन्दकरसुखी स्तुत्यर्हो मधुमद्वार्तः निःशोकः शोकनाशनः स्मृतिमान् स्मृतिसारज्ञः कृतपुण्यः श्रितागमः अचिन्त्यमहिमाकारः रमेशध्यानतत्परः शिष्यसन्दोहसंवीतः दीनलोकदयापरः आपदुद्धारणः सौम्यः तपनीयद्युतिः प्रभुः वासुदेवाश्रयो योगी यतिश्रेष्ठो दयानिधिः सिद्धयोगी जनाराध्यः योगविद्याविशारदः बहुश्रुतो तालवृन्त बाहुः बहुजनाश्रयः यशोवान् रामनामैश्वर्य
पुष्टिमान् पुरुषर्षभः विनीतो मुनिवृत्ताढ्यः विनतासुतभावुकः जनकादिसमः ज्ञानी कैवल्ये गोचरः सुखी गुणग्राही स्थितप्रज्ञः रामध्यानपरेन्द्रियः रामध्यानोन्मुखप्राणः नामविद्याविशारदः अश्वत्थवृक्षसदृशः धीरोदात्तसमाकृतिः दीनलोकसमाराध्यः बिम्बाधरमनोहरः दशकण्ठरिपुध्यानशीलसीतापतिप्रियः आकाङ्क्षरहितौदार्यः रामैश्वर्यसमन्वितः कोदण्डिसंश्रयो मूर्खपाषण्डजनशिक्षणः विकाररहितज्ञानी साकेतपतिसेवकः कवितारससारज्ञः परिपालितसज्जनः दिव्यप्रेमगुणोत्तुङ्गः राघवप्रियनन्दनः लोकभद्रप्रियः साधुः लोकनाथसमाश्रयः लोककामप्रदो अगम्यः शरण्यार्थिशरण्यदः वेदान्तशास्त्रसारज्ञः सर्वविद्यासु पण्डितः पुष्टबोधः पुष्टचित्तः पुष्टधीः पुष्टमानसः रामनामध्यानपुष्टः श्रीपति श्रीदयापरः भक्तसङ्कष्टहरणः रामोपासनतत्परः रामदूतमर्कटेश सेवकः रामपूजकः ज्ञानशास्त्रविचारज्ञः सकलज्ञानसागरः कुन्दप्रसूनदन्ताभः मन्दस्मेरमुखाम्बुजः वन्दनीयपदद्वन्द्व मृदुभाषणपण्डितः ध्यानयोगविशेषज्ञः रामगानप्रवर्तकः श्रीरामभजनासक्तः सीताकान्तप्रियक्रियः श्रीरामगुणसंसक्त श्रीरामस्थिरमानसः श्रीरामानन्दसम्पूर्णः रामानुजनुतिप्रियः संसारगतदोषादि वारणः धरणीसुतः रावणारिपदासक्तः शरणार्थिजनादरः परमाद्भुतचारित्रः तरुणार्कनिभाकृतिः सन्न्यासाश्रमसंसेवी रामविन्यस्तमानसः कृपाधारो गुणाधारः रामभक्तिकलाम्बुधिः समस्तगुणसम्पन्नः समस्तसुखदायकः समस्तजनताधारः समस्तेन्द्रियनिग्रही पूर्णचन्द्राननः पूर्णः पूर्णरामगुणान्वितः
पूर्वपुण्यफलश्रेष्ठः पूर्वपुण्यप्रदर्शनः निर्मलास्यो भवत्राता श्रीकान्तपदचिन्तकः स्तोतव्यगुणचारित्रः सर्वकार्यविदाम्बरः आश्चर्यभक्तिनिलयः विश्वक्षेमविधायकः ब्रह्मवित् ब्रह्मनिष्ठश्च लोकसाक्षी सुरोपमः विवस्वत्कान्तिसंयुक्तः विपुलायतलोचनः ध्वस्तसन्देहवचनः बृहस्पतिसमो गुरुः स्वच्छबुद्धिः स्वच्छमूर्तिः स्वच्छशीलगुणोज्ज्वलः स्वच्छनेत्र स्वच्छभावः भक्तसौहार्दसंयुतः श्रुत्यन्तबोधकाचार्यः श्रुत्युक्तगुणसंयुतः पृथिवीनारीधनद्वेषी गृहाश्रमविरक्तिमान् अकळङ्कमनोबुद्धिः सौमनस्य गुणाकृतिः भवसन्तप्ततापघ्नः भक्तिवैभवभूतिमान् स्थिरवैराग्यचित्ताढ्य स्मितसुन्दरनेत्रवान् सद्बुद्धिशीलगुणवान् इष्टार्थसुखदायकः विवेकमतिसम्पन्नः प्रतिभाज्ञानसंयुतः जानकीरमणा रामः संसारतरणोडुपः जय राम वचोद्घोषी रामनिष्ठापरायणः परिपूतस्वभावश्च परिपूतगुणाधिकः परिपूतेन्द्रियग्रामः परिपूतक्रियावलिः सिद्धमान्यः सिद्धगुणः सिद्धसङ्घसमाश्रितः सिद्धागमपरिज्ञानः सिद्धयोगिपुरोगमः विशालाक्षो विशालास्यः विशालहृदयान्वितः विशालगुणसम्पन्नः विशालकरपङ्कजः विशालफालनिटिलः विशालकरुणालयः विशालदीर्घनयनः विशालाकृतिसुन्दरः दान्तशान्तः शान्तियुक्तः ज्ञानवैराग्यपुष्कलः सत्कृतिः सुकृतिः प्रौढः महादीपः महेश्वरः पुण्यवैभववाराशिः विश्वकल्मषनाशनः सव्यमार्गगतो राम रामानुजसमुत्सुकः ब्रह्मेन्द्रसदृशाकारः सर्वतापविवर्जितः वन्दारुजनमन्दारः जनसन्देशपण्डितः निर्मलास्यो भवत्राता सौम्यकार्यविदाम्बरः सर्वसंश्लाघ्यचारित्रः श्रीकान्तपदपूजकः स्वच्छबोधः स्वच्छकीर्तिः स्वच्छभावगुणोज्ज्वलः भगवान् भगवच्चित्तः भगवद्गुणसंयुतः भाग्यवान् भर्गभक्तश्च भगवत्प्रियभाजनः भगवद्गुणसुप्रीतः
भर्गमङ्गलविग्रहः भगवद्भक्तिपुष्टश्च भगवन्नाम संश्रितः भगवद्रूपमूर्तिश्च भगवत्सत्त्वसंयुतः भगवन्नाम संरक्तः भगवन्नामदेशिकः भगवन्नाम सन्तुष्टः भगवन्नामवर्धनः भगवत्पूजनासक्तः भगवद्रूपदर्शनः भगवन्नामशीलश्च भगवद्ध्यानसंस्थितः पुण्यभागवतः श्रेष्ठः पुण्यभागवताश्रयः भगवत्तपसा पुष्टः भगवद्रूपसुन्दरः भगवद्भक्तिमान्यश्च भगवद्रामसेवकः भगवद्भक्तसुलभः भगवद्भक्तलालितः भगवद्भक्तसंवीतः भगवद्विष्णुसेवकः भगवन्मन्त्रवेत्ता च भगवत्पूजनप्रियः देवकी गुणसन्तुष्टः देवकी दत्तभोजनः देवकी कृतशुश्रूषः देवकी भक्तिहर्षितः देवक्या भक्तिभावेन समर्चितपदाम्बुजः देवकी सेवया तुष्टः देवकी भजनप्रियः देवकी तपसाराध्यः देवकीष्टवरप्रदः रामनाममन्त्रपुष्पैः देवक्या कृतपूजनः हरिप्रियो हरौ भक्तः हरिभक्तिमताम्बरः हरिष्टः हरिनामेष्टः हरिचित्तः हरेर्मतः हरिनामप्रीतिकरः हरिसङ्कीर्तनप्रियः हरिसेवाकरो राम हरिसम्मतजीवनः हरिरामगुणोपेतः हरिसेवासमुत्सुकः हरिनामध्यानशीलः हरिनामरुचिप्रियः हरिभागवतश्रेष्ठः हरिनामकथाप्रियः सीताराघवयोरिष्टः नरनारायणप्रियः रामनारायणाकाङ्क्षी नरनारायणाकृतिः हरिनारायणश्रीश कृष्णरामस्तुतिप्रियः श्रीवैद्यनाथसन्तुष्टः कलौ प्रत्यक्षदैवतम् कलौ मानुषवेषाढ्यः कलितसन्त्राणदेवता कलिपापविदूरश्च कलिपापविनाशनः कलिदोषपरित्यक्तः कलौ मानवपूजितः सुन्दरात्मा सुन्दराङ्गः सुन्दरश्रीपदाम्बुजः सुन्दराभाषणः शुद्ध सुन्दराननपङ्कजः भक्तिशास्त्ररहस्यज्ञः योगशास्त्रविशारदः योगतन्त्रेषु निपुणः योगज्ञानविदाम्बरः योगशास्त्रविचारज्ञः नामपाठेषु पण्डितः सर्वतन्त्रस्वतन्त्रश्च त्रिदशाधीशसंमितः जनमङ्गलसन्धाता जनपालनपण्डितः
प्रपन्नजनताधारः विश्वनाथकृपाश्रयः विश्ववैभववाराशिः विश्वलोकसमीप्सितः स्थूललोकपरित्राता सूक्ष्मदैवगुणाश्रयः सौमनस्य निधिः स्तव्यः सत्यमार्गस्थितः सदा सर्वपुण्यस्वरूपे च पुण्यपालनलोलुपः कापट्यगुणविद्वेषी पापारण्यदवानलः भवाब्धितारणोपायः कपर्दिक्षेत्रसंश्रयः सहस्रनामसन्तुष्टः सहस्रगुणसंश्रयः सहस्रजनसम्पूज्यः वैद्यनाथवरप्रदः करुणागुणवारीशः भवतारणदैवतम् सहस्रनामसम्पूज्यः सहस्रनाममन्त्रवान् कोदण्डरामसंसेवी योगिरामः कृपानिधिः सुरत्कुमारयोगीन्द्रः रक्षतु आचन्द्रतारकं सहस्रनामसन्तुष्टः रामानुग्रहदायकः शाक्तश्रीवैद्यनाथेन स्तुतं नाम सहस्रकम् आयुरारोग्यम् ऐश्वर्यं पठतां भवति ध्रुवम्।